राम जय जय राम। ओ अचिन्त्या व्यक्त रूपाय निर्गुणाय गुणात्मने गुणात्मने समस्त जगदाधार जगदाधार मूर्तये मूर्तये ब्रह्मणे नमः। नमः। ॐ ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुविष्णु गुरुर्देवो गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम। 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 सर्वेभ्यो नमो नमः। अयि भो मित्राणि, अस्माकं चर्चा सूर्य सिद्धान्तस्य स्पष्टाधिकारे प्रचलति। सूर्य सिद्धान्तस्य स्पष्टाधिकारे अस्माभिः कथम कथम एकस्मिन् वृत्ते कथम मध्यम ग्रह उच्च अनयोः आधारेण कथम केन्द्रस्य ज्ञानं क्रियते, कथम मंद केन्द्र शीघ्र केन्द्रस्य ज्ञानं क्रियते, मंद केन्द्र शीघ्र केन्द्रस्य ज्ञानं कृत्वा कथम भुजज्जायाः गतांशानाम् आधारेण भुजज्जायाः कोटिज्जायाः ज्ञानं कथं क्रियते, कथम गम्यांशानाम् आधारेण कोटिज्या भुजज्यायाः मानम् अस्माभिः ज्ञायते। प्रथमपादे कथं गणना कर्तव्या, प्रथमपादे गतांशानां ज्या भुजज्या गम्यांशानां ज्या कोटिज्या, एवमेव तृतीयपादे गतांशानां ज्या भुजज्या गम्यांशानां ज्या कोटिज्या भवति। तर्हि द्वितीय चतुर्थे च पादे, द्वितीय पादे गतांशानां ज्या कोटिज्या गम्यांशानां ज्या भुजज्या, एवमेव चतुर्थे पादे गतांशानां ज्या कोटिज्या गम्यांशानां ज्या भुजज्या भवति। अनेनैव प्रकारेण प्रत्येकस्मिन् पादे गतांशानां ज्या भुजज्या भवति वा कोटिज्या भवति तद् संबन्धित ज्ञानम् अस्माभिः अधीतं। तदा कथं ज्ञायते, केन्द्रं प्रथमे पादे अस्ति वा द्वितीये पादे, तृतीये पादे वा चतुर्थे पादे अस्ति, तद्विषयम् उपस्थापयामि। यदा उच्चात् उच्चात् नाम मंदोच्चात् वा शीघ्रोच्चात् मध्यम ग्रह यदि विशोध्यते चेत तदा केन्द्रं प्राप्यते। केन्द्रं यदि मध्यम ग्रहात् क्षमामि, यदि उच्चात् मंद मंद उच्चात् मंद उच्चात् यदि उच्चात् मंद उच्चात् यदि मध्यम ग्रह विशोध्यते तदा यदमानं भवति तदमानं भवति मंद केन्द्रम्। यदि शीघ्रोच्चात् यदि मध्यम ग्रह विशोध्यते तदा शीघ्र केन्द्रम्। यदि केन्द्रम् अस्माकं पार्श्वे अस्ति तदा द्रष्टव्यं केन्द्रमानं कति राश्यात्मकं भवति। यदि केन्द्रमानं तिरिराशितः न्यूनं स्यात्, तिरिराशितः न्यूनं स्यात् तदा तस्य केन्द्रस्य स्थितिः प्रथमे पादे एव। यदि केन्द्रं भवति तिरिराशितः अधिकं षड्राशितः न्यूनं स्यात् तदा तदा तत्र तत्र भवति द्वितीय पादे तस्य स्थिति। यदि केन्द्रं तिरिराशितः अधिकं षड्राशितः न्यूनं स्यात् तदा तस्य स्थिति द्वितीय पादे। यदि केन्द्रं षड्राशितः अधिकं नवराशितः न्यूनं स्यात् तदा तृतीय पादे। यदि केन्द्रं नवराशितः अधिकं स्यात् तदा चतुर्थे पादे तस्य स्थितिः भवति इति अस्माभिः पूर्वमेव ज्ञातम्। अत्र पुनः एकवारं तदा यदि कथं भुजज्यायाः कोटिज्यायाः ज्ञानं क्रियते,
अस्माभिः प्राप्तं चत्वारः पादाः भवन्ति। प्रत्येकस्मिन् पादे ग्रहाणां केन्द्रं ग्रहस्य केन्द्रं भवितुम् अर्हति। तर्हि तत्र गतांशानां ज्या भुजज्या कोटिज्यायाः भवितुम् अर्हन्ति। समपादे अपि तद्वदेव। तर्हि तदा अत्र शङ्का जाता, यदि त्रिराशितः न्यूनं स्यात् तदा भुजज्यायाः साधनं कथं, कोटिज्यायाः साधनं कथं। यदि प्रथमे पादे यदि गतांशाः भवन्ति तदा गतांशा एव केन्द्रांशाः भुजांशाः, तत्र भुजांशानां ज्या भुजज्या एव भवति। तर्हि तान् भुजांशान् तान् गतांशान् त्रिराशितः विशोध्यते चेत् तदा गम्यांशाः प्राप्यन्ते। गम्यांशानां ज्या कोटिज्या भवति, तद् प्रथमे पादे भवति। एवमेव क्रमेण द्वितीय पादे कथं गणना क्रियते। यदि केन्द्रमानं त्रिराशितः अधिकं भवति, षड्राशितः न्यूनं स्यात्, त्रिराशितः अधिकम् अस्ति, षड्राशितः न्यूनं स्यात्, तदा गणना कथं। तदा ततः तस्मात् मानात् नाम केन्द्रस्य यद् राश्यंश कला विकलात्मक मानम् अस्ति ततः केन्द्रं विशोध्यते। केन्द्रं नाम क्षमामि, अत्र पुनः एकवारं, यदि केन्द्रमानं त्रिराशितः अधिकम् अस्ति, षड्राशितः न्यूनं स्यात्, तदा तस्य केन्द्रस्य स्थितिः द्वितीये पादे। तदा केन्द्रस्थानात् अस्माभिः विशोध्यते त्रयराशयः। त्रिराशि विशोधनेन यद् मानं भवति तद् गणनायोग्यमानम्। यतोहि त्रयाणां राशीनां गणितं तु प्रथमे पादे अभवत्, परन्तु द्वितीय पादे यद् मानं गतं तस्य आनयनेन एव कोट्यंशानां ज्ञानं भवितुम् अर्हन्ति। यतोहि द्वितीय पादे गतांशानां ज्या कोज्या भवति, द्वितीय पादे गतांशानां ज्या कोट्यंशाः, कोट्यंशानां ज्या कोटिज्या द्वितीय पादे अस्ति। एवमेव षड्राशितः यदि केन्द्रं विशोध्यते चेत् केन्द्रमानं यथा राश्यंश कला विकलात्मकं भवति केन्द्रांशमानं, तदा केन्द्रांशमानस्य विशोधनेन षड्राशितः यद्मानं तत्र अवशिष्यते तद्मानं तत्र भवति गम्यांशमानं। षड्राशितः केन्द्रांश विशोध्यते कदा, यदि केन्द्रमानं त्रिराशितः अधिकं षड्राशितः न्यूनं स्यात्, तदेव एवं कर्तव्यम्। तदा किं क्रियते, षड्राशितः केन्द्रस्य राश्यंश कला विकलात्मकं विशोध्यते। यदा यद् शेषं प्राप्यते तद् शेषं भवति गम्यांशाः। द्वितीय पादे गम्यांशाः भुजांशा भवन्ति, भुजांशानां ज्या भुजज्या भवति। एवमेव तृतीय पादे केन्द्रस्य यदि स्थितिः स्यात्, कथं ज्ञायते, केन्द्रमानं यदि षड्राशितः अधिकं नवराशितः न्यूनं स्यात्, तदा केन्द्रं तृतीय पादे। यदि केन्द्रं तृतीय पादे स्यात्, तदा गणना कथं कर्तव्या। तदा तत्र तस्मात् केन्द्रमानात् षड्राशि विशोधनेन यद् मानं भवति तद्मानं भवति गतांशमानं। गतांशाः एव भुजांशाः तत्र तृतीय पादे भवति। यदि गतांशाः एव भुजांशाः भवन्ति तदा भुजांशानां ज्या भुजज्या तृतीय पादे अपि गतांशानां ज्या भुजज्या भवति यथा प्रथमे पादे। एवमेव नवराशितः केन्द्रमानं विशोधनेन, केन्द्रस्य राश्यंश कला विकलात्मक मानं विशोधनेन यः राश्यंश कला विकलात्मक मानम् अस्माभिः प्राप्तं तद् मानं भवति गम्यांशत्वेन। गम्यांशाः ते भवन्ति। गम्यांशाः तत्र तृतीय पादे गम्यांशाः कोट्यंशा भवन्ति, कोट्यंशानां ज्या कोज्या वा कोटिज्या भवति इति तृतीय पादे। एवमेव चतुर्थे पादे यदि केन्द्रं स्यात्, कथं ज्ञायते चतुर्थे पादे केन्द्रम् अस्ति, उच्चात् मध्यम ग्रह विशोधनेन यद्मानम् अस्ति तद्मानं यदि नवराशितः अधिकं स्यात्,
तदा तस्य स्थिति चतुर्थे पादे इसमें इति शास्त्रे उक्तम। तदा कथम गणना कर्तव्या, तदा किं क्रियते, द्वादश, तदा केन्द्रमानात् नवराशि विशोधनेन, केन्द्रमानात् नवराशि विशोधनेन यद् मानं भवति तद् भवति गतांशः। चतुर्थे पादे गतांशः भवति कोट्यंशाः, कोट्यंशानां ज्या कोज्या वा कोटिज्या भवति इति चतुर्थे पादे। एवमेव द्वादश राशितः केन्द्रं विशोधनेन यद् मानं भवति तद् मानं भवति गम्यांशमानं। गम्यांश भवति चतुर्थे पादे भुजांशाः, भुजांशानां ज्या भुजज्या भवति चतुर्थे पादे। एवमेव प्रकारेण प्रथमे द्वितीये तृतीये चतुर्थे च पादे कथं गणना भुजज्यायाः कोटिज्यायाः, कथं भुजांशाः कोट्यंशाः कथम् आनेते, कथम् अस्माभिः प्राप्यते, तेषाम् आधारेण भुजज्यायाः कोटिज्यायाः आनयनम् अस्माभिः कृतं वा क्रियते। अयि भौमित्राणि, यदा भुजज्यायाः कोटिज्यायाः ज्ञानम् अस्माभिः प्राप्तं तदा उदाहरणत्वेन तत्र हयस्तन्दिने यद् मया उपस्थापितं तद् एकवारं पुनः उपस्थाप्य अग्रे चलामः, यतोहि तस्य अन्योन्य आश्रित सम्बन्धः अस्ति। केचन अनुमनन्ति केवल स्पष्टाधिकारात् एव पठनीयं, यतोहि सामान्यतया मध्यमाधिकारस्य ज्ञानं भवत्येव। परन्तु यदा कदापि यदि सूर्यसिद्धान्तस्य स्पष्टाधिकारस्य अध्ययनं क्रियते ततः प्राक् मध्यमाधिकारस्य अध्ययनम् अवश्यमेव कर्तव्यं, यतोहि तस्य आधारेणेव स्पष्टाधिकारस्य अध्ययने सरलता भवत्येव। अत्र आदौ स्पष्टाधिकारे एव ज्या साधन प्रसंगे ज्या कथं ज्या साधनीया तद संबंधी चर्चा जाता। तत्र 24 ज्या पिण्डानां मानमपि उपदिष्टं। तत्रापि उत्कर्मज्यायाः मानं कथं ज्ञायते, उत्कर्मज्यायाः 24 उत्कर्मज्या पिण्डानां मानानि कानि भवन्ति, तेषां विषये तत्र उपस्थापनं जातम्। अधुना हयस्तन्दिने अस्माभिः यद् पठितं तद् आसीत् तस्य मानं तदासीत् अभीष्टज्यामानं। यदि चापः अस्ति तदा अभीष्टज्या कथं ज्ञायते तत्सम्बन्धी एकवारम् उपस्थापनं करोमि। थोड़ा डिलीट हो गया क्या? अत्र पश्यन्तु मित्राणि, हयस्तन्दिने यद् अस्माभिः आस्वादितं श्लोक संख्या 31 32 श्लोक संख्यायां स्पष्टाधिकारे यत् अभीष्टज्यायाः साधनं कथं भवेत् तद् प्रसंगे, तस्मिन् प्रसंगे कथं ज्ञायते, कथं गणना अभीष्टज्यायाः क्रियते तद्विषयकम् उपस्थापनम् अत्र क्रियते। मन्दोच्चः सर्वादौ अत्र पश्यन्तु, मन्दोच्चः अत्र मन्दोच्चः अस्ति, पश्यन्तु। मन्दोच्चात् मध्यम ग्रह विशोध्यते।
मंदोच्चात मध्यम ग्रह विशोध्यते सर्वादौ तदा केन्द्रं लभ्यते। यदि मंदोच्चः अस्ति तदा मंद केन्द्रम, यदि शीघ्रोच्चः अस्ति तदा शीघ्र केन्द्रम प्राप्यते। अत्र शीघ्र केन्द्रम अस्माभिः कल्पितं द्विराशयः दश अंशाः केन्द्रत्वेन अत्र अस्माभिः कल्पितं। तदा एतेषां राशीनाम् एतेषाम् अंशानां कलात्मकमानं क्रियते। किमर्थं? तत्त्वयमयी भक्ताः तत्त्वाः क्रियन्ते, लिप्ताः क्रियन्ते। लिप्तः नाम कला, कलात्मकमानं सर्वादौ कर्तव्यम्। अतः राशिसङ्ख्यायां 32 गुण्यते, तेन अंशात्मकं मानं भवति राशीनां। तदा राशीनाम् अंशात्मकमाने अत्र राशिस्थाने द्विसङ्ख्या, तस्यां संख्यायां 32 संगुण्यते, तदा षष्ठी संख्या भवति। षष्ठी संख्यायां 10 योजनेन 70 अंशाः भवन्ति। 70 अंशाः केन्द्रांशाः। तदा केन्द्रराश्यंशाः के? राशिद्वयं 10 अंशाः, केन्द्रांशाः के? 70 अंशाः केन्द्रांशाः। केन्द्रकला किमस्ति तद् ज्ञायते। 70 अंशात्मक माने षष्टिभिः संगुण्य यदमानं भवति तदमानमस्ति 200 अधिकं 4सहस्रम्। एतावत् मानमस्ति भुजकलायाः, एतावत् मानमस्ति केन्द्रकलामानं। केन्द्रकलामानम् एतद् अस्ति। यतोहि केन्द्रं त्रिराशितः न्यूनमस्ति, अतः एतद् मानं भुजांशत्वेन गृह्यते। गतांशाः, यतोहि प्रथमे पादे गतांशा एव भुजांशाः, भुजांशानां ज्या भुजज्या भवति। अत्र भुजांशाः भवन्ति, भुजांशान् भुजकलाकृतम्, अत्र भुजकलामानं प्राप्तं 4200 एतद् मानम् अस्ति भुजकलामानं। यदि भुजकलामानम् अस्ति चेत् तदा भुजकलामाने ज्या का तस्य साधनम् अत्र कथं भवेत् तद् सम्बन्धी चर्चा क्रियते। अत्र पुनः एकवारं शास्त्रपंक्तौ पश्यामः। लिप्ता तत्त्वयमयी भक्ताः, लिप्त यानी कलात्मक मानं क्रियते। तत्त्व 25 तत्त्वानि भवन्ति, 25 तत्त्वानि भवन्ति। यम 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 शब्देन अंकद्वयं स्वीक्रियते। कालः यमराजः, यमराजः भवति, अपरश्च शनि, अन्यो कृते यम शब्दः प्रयुज्यते। अतः यम शब्देन अंकद्वयं। तत्व नाम 25 तत्वानि, यम नाम 2। तत्र तत्व यम शब्देन 25+200 संख्या अत्र अस्ति। लिप्ता तत्व यमैः, लिप्ताः नाम 25 कलात्मकमानं, 25+200 तत्व यमैः मानम् अस्ति। लिप्ताः लिप्त तत्व यमैः अत्र आगतम्। अत्र पश्यन्तु, यत्र केन्द्रस्य अंशाः क्रियन्ते, केन्द्रांशाः भवन्ति, केन्द्रांशान् केन्द्रकला भवन्ति। अत्र केन्द्रकलामानं त्रिराशितः न्यूनमस्ति, अतः केन्द्रकला एव भुजांशाः भवन्ति। भुजांशाः नाम अत्र भुजज्या। अत्र भुजज्यायाः साधनं कथमस्ति अत्र उपस्थाप्यते। अत्र पश्यन्तु, अत्र 4200 इत्यस्मिन् संख्यायां 25+200 इत्यनेन विभज्यते। यतोहि शास्त्रे लिखितं लिप्ता तत्त्वयमयी भक्ताः, तत्त्वयमैः भक्ता अत्र क्रियन्ते 25+200। तदा गतचापः आयाति। गतचापः भवति 18 चापाः आयन्ति। यतोहि एतावत् माने कति चापाः व्यतीताः, कति चापाः गताः, तस्य आनयनं भवति अत्र लब्धरूपेण। लब्धं गतजापिण्डकं गतम्, एतत् जापिण्डकं गतम्, एतावत् जापिण्डकम् 18 चापाः व्यतीताः इत्युक्ते 18
ज्या पिंडानि अपि व्यतीतानि। यतोहि यावत् यावत् अस्ति चाप संख्या तावदेव अस्ति ज्या संख्या, परंतु माने भेदा अस्ति, संख्यायां भेदा नास्ति। अत्र शेषत्वेन अस्माभिः पंचाशत्याधिक एकशतम् अत्र अस्माभिः प्राप्तम्। भागफल रूपेण लब्धि रूपेण 18 संख्या, 18 गतचापाः, गतचापेषु गत जा अत्र अस्माभिः प्राप्यते। गतजा अपि 18, यतोहि चापः अपि 18 अस्ति। अतः गतचापः गतजा अनयोः साम्यमस्ति, केवल अंके माने माने भेदः एव। अत्र शेषत्वेन एतद् मानमस्ति। अतः अत्र त्रैराशिक अनुपातः अस्माभिः स्थापितः। त्रैराशिक अनुपातेन किं क्रियते? अत्र 18 गतचापाः व्यतीताः, 18तमी चापस्य जामानम् अत्र एतावत् अस्ति, सप्तसप्तत्याधिक 1,000 कलात्मकमानम् अस्ति 18तमी जामानम्। एवमेव गम्य चापः भवति। गम्य चापः नाम गतचापात् अग्रिम चापः अस्ति गम्य चाप। गम्य चाप माने गम्य 18 व्यतीताः, तदा गम्य चापः भवति 19। अतः 19तमी चापस्य जा भवति 650 कलात्मकमानम्। अतः अत्र एतावत् मानम् अस्ति 18तमी चापस्य 18तमी जामानम्। एक ऊनविंशति चापस्य 19तमी चापस्य 19तमी जामानम् अत्र अस्माभिः प्राप्तम्। अनयोः अन्तरम् अत्र क्रियते। अनयोः अन्तरं नाम भवति गतगम्यान्तरम्। अत्र गतगम्यान्तरम् अत्र अस्माभिः साध्यते। गतगम्यान्तरेण किं भवति? गतगम्यान्तरेण एव एतत् संबन्धित ज्ञानम् अत्र अस्माभिः प्राप्यते। कथं? पश्यन्तु, 19तमी चापः अस्ति, 19तमी चापः अस्ति। 19तमी चापस्य ज्या एतावत् अस्ति 650 230 कलामितम्। तदा एतस्मात् 19तमी चापस्य जामानात् 18तमी चापस्य जामानं विशोध्यते। अत्र विशोधनेन मानं यथा अस्माभिः प्राप्तं तद् मानम् अस्ति 79 मानम् अत्र अस्माभिः प्राप्यते गतगम्यान्तरेण। गतगम्यान्तरेण नाम गतचापा या अस्ति तच्च मानमपि स्वीक्रियते, गम्यचापा या अस्ति तस्य मानमपि स्वीक्रियते। अनयोः अन्तरेण एव एतस्य सम्यक् ज्ञानं भवितुमर्हति। उल्टा दिख रहा है क्या? रिपुदमन जी रोकिए एक बार। पश्यन्तु, अत्र 18तमी चापस्य 18तमी जा माने गत चाप 18तमी चापस्य 18तमी ज्यामानम् अत्र विशोधनेन मानम् अत्र अस्माभिः यत् प्राप्तं तद्मानं वर्तते 79 मानम् अत्र कलात्मक मानम् अत्र गतगम्यान्तरेण प्राप्तम्। अत्र गतगम्यान्तरमानम् अधिकं न्यूनं वा भवितुमर्हति, यतोहि तस्य आधारः अस्ति चापस्य ज्यामानं। यदि चापः न्यूनं स्यात्, न्यूनं नाम पंचमी, चतुर्थी, अष्टमी, नवमी, तदा यथा चापमानं न्यूनम् अस्ति तथा
तदा तथा अन्तरं गतगम्यान्तरेण वृद्धिः भवति। यदि 19तमी चापः 20तमी चापः अनयोः अन्तरं क्रियते तदा 79 इतः न्यूनम् अस्ति तद्मानम् अवश्यमेव। अतः यथा यथा चापे चापे वृद्धिः भवति तथा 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 अंतरे जामानयोः अंतरे गतगम्यान्तरेण अंतरस्य ह्रासः तत्र भवति। अनेन किं ज्ञायते? अनेन ज्ञायते यथा यथा मानम् अधिकम् अस्ति, यथा यथा मानम् अधिकम् अस्ति चापस्य मानम् अधिकम् अस्ति तथा तथा अभीष्टजामाने तत्र किञ्चित् ध्यातव्यं वर्तते गतगम्यान्तरम्। अतः त्रैराशिकनुपातः अत्र स्थापितः। यतोहि प्रत्येकस्य चापस्य मानं तु 25+200 कलामितम् अस्ति। एतस्मिन् माने ज्यामानं भवति 79 नाम 79 मानम् अत्र अस्ति। एककलात्मक चाप माने ज्यामानम् अत्र अनुपातः अत्र स्थापितः। अत्र किं 50+100 चापात्मके माने ज्यामानं किमस्ति? अत्र यदा गणितद्वारा आगतम् एषा प्रक्रिया या वर्तते तस्य आधारेण यथा अस्माभिः प्राप्तं तदा तदा भवति अनुपातः तदा राशिकनुपातेन द्वारा। तदा 250 कला 40 विकला एतद्मानं प्राप्तं 50+1 अंशात्मकमाने ज्यामानम्। अत्र अनेन किम् अस्ति? अनेन अस्माभिः ज्ञायते यत् कथम् अभीष्टचापस्य आधारेण अभीष्टज्यायाः मानं प्राप्तं। यतोहि 18तमी चापस्य ज्या पूर्वमेव 770+1 कलात्मकम् तस्मिन् माने 50+1 कला चापस्य इतोपि मानं तत्र ज्या मानं तत्र योज्यते। तद्मानं भवति 40 विकला अधिक 39 कलाधिक 230 कलात्मकमानम् अस्ति। तर्हि 200 कलात्मक चापस्य माने एतावत् ज्यामानम्। यथा अस्माभिः अभीष्टचापः अस्माभिः स्वीकृतः 4200 एतावत् चापः अत्र अस्माभिः स्वीकृतः कलात्मक चापः। तदा एतस्मिन् चापमाने अभीष्टज्यामानम् अत्र अस्माभिः 3229 कला 40 विकला एतावत् मानम् अत्र अस्माभिः गणितद्वारा प्राप्तम्। एतस्य उपस्थापनम् अद्य पुनः किमर्थम्? यतोहि यदि एतस्य संस्कारः अस्ति चेत् तदा एतस्य प्रत्यगमनं कथं भवेत्? अरे जैसे आए हैं वैसे वापस जाएंगे। अत्र यद् मानम् अत्र उपस्थापितं तस्य विपरीत क्रमः कथं भवेत्, विपरीत गमनं कथं भवेत् तद् संबन्धित ज्ञानम् अद्य उपस्थापनीयं वर्तते। अतः तत्र गणना कथं कर्तव्या तस्य आधारेण यदि ज्या अस्ति अभीष्ट ज्या अस्ति तस्य ज्या मानं कथं साध्यते तद् अद्य उपस्थापनीयं वर्तते। अभीष्ट ज्या आधारेण अभीष्ट चापस्य ज्ञानं कथं भवति तद्विषयकं ज्ञानम् अद्य उपस्थापनीयमस्ति। अत्र पश्यन्तु एकवारम् उपस्थापयामि। पुनः एकवारं प्रश्नम् उपस्थाप्यते। यदा यदा चापः अस्ति तस्य ज्या कथं ज्ञातव्या? यतोहि चापः तु केवल यत्र यत्र 225 इत्यस्य अनुपातेन एव चापाः उपदिष्टाः। यतोहि ज्यापि तेषां स्थानानाम् एव उक्तं, परन्तु
भुजज्यायां वा भुजांशानां वा कोट्यंशानां मानं ततः येषां चतुर्विंशति चापानां मानानि तत्र उपदिष्टानि ततः किंचिद अग्रे वा पृष्ठे तेषां कोट्यंशानां वा भुजांशानां स्थितिः भवितुमर्हति तदा तस्य ज्ञानं कथं भवेत् अभीष्टचापस्य ज्यामानं कथं भवेत् इति धिया एतद् उपस्थापितम्। अद्य यदि ज्यामानम् अस्ति अभीष्टज्यामानम् अस्ति तदा चापमानं कथं ज्ञायते एतस्मिन् विषये अद्य वक्तव्यं वर्तते। पश्यन्तु। कदाचित् सुधीश महोदयः तत्र इष्टपेष्णमस्ति इति धिया गतवान्। अस्तु, सर्वे पिष्टपेष्णं न स्वीकुर्वन्ति। तत् पश्यन्तु। हाँ जी, सागर साहब इधर आ जाइए। तो ना इसमें कौन इधर ऊपर लेते कौन। दिख रहा है? ये दिख रहा है? अत्र अभीष्टचापः अभीष्टचापः कः इति प्रश्नः। अभीष्टज्या का हयस्तन दिने अस्माभिः यथा गणितद्वारा प्राप्तं तद् लिखामः। 3229 कला 40 विकला एतावत् मानमस्ति ज्यामानं। तर्हि एतस्य ज्यामानस्य चापः कः इत्यस्य आनयनं कथं भवेत् तत्सम्बन्धी अत्र उपस्थापनं क्रियते। अत्र सर्वादौ किम् उच्यते? ज्यां प्रोञ्झ्य शेषं ज्यां प्रोञ्झ्य एतस्य सन्निकषे कस्य ज्या वर्तते तद् सर्वादौ दर्शनीयम्। पुनः एकवारं सर्वादौ दर्शनीयं यत् कस्य चापस्य मानस्य समीपे एतस्य मानम् अस्ति तद् सर्वादौ अत्र ज्ञायते। अत्र अस्माभिः पूर्वमेव ज्ञातम् अष्टादशतमी चापस्य मानं 3177। अत्र पश्यन्तु। सर्वादौ अस्माकं पार्श्वे अभीष्टज्या अस्ति। तस्याम् अभीष्टज्यायां तदा कथं ज्यामानं ज्ञायते तत्सम्बन्धी अत्र उपस्थापनं क्रियते। तदा किं क्रियते? अभीष्टज्या अस्ति, चापः कः तद् प्रश्नः, सः प्रश्नः। तदा एतस्याम् अभीष्टज्यामानात् सर्वादौ सन्निकटे यः चापः अस्ति यस्य ज्या अस्ति समीपे किञ्चित् न्यूनं तद्मानं अत्र स्वीक्रियते। अष्टादशतमी चापस्य
ज्यामानं किम् अस्ति 3177 कला। तदा अनयोः अन्तरं क्रियते। अत्र अन्तरं, तदा अन्तरेण किं प्राप्तं? 40 कला, 52 कला, 40 विकला। अत्र पश्यन्तु, अत्र किं प्राप्तं? शेषत्वेन सर्वादौ अभीष्टचापः स्वीकृतः, तस्मात् तस्मात् सन्निकषा ततः किञ्चित् न्यूनं मानं यस्य अस्ति ततः तस्य मानस्य विशोधनम् अत्र क्रियते। तद् मानमस्ति 18तमी चापस्य मानं, तस्य मानं भवति 3177। इतः अधिकं मानं 19तमी चापस्य मानम् इतः अधिकम् अस्ति। तद् मानमस्ति 3256। 3256। तदा एतद् मानम् अधिकम् अस्ति। अभीष्टज्यामानात् एतद् मानम् अधिकम् अस्ति 19तमी चापस्य। अत्र पश्यन्तु, एकवारं पुनः मित्राणि पश्यन्तु। अत्र किमस्ति? अत्र अभीष्टज्यामानम् अत्र उपस्थापितं। तदा अभीष्टज्यामानं कस्य चापस्य ज्यामानस्य समीपे, तदा इतः किञ्चित् न्यूनम् अस्ति 18तमी चापस्य ज्या। अतः तस्य मानं विशोध्यते। तदा यद् शेषत्वेन लभ्यते, अत्र शेषं लब्धं। तदा एतस्मिन् शेषे, एतस्मिन् ज्यात्मके शेषे कियन्तः अंशाः चापात्मकम् अस्ति तस्य ज्ञानम् अत्र करणीयम्। तदा किं क्रियते? अत्र 19तमी चापस्य ज्या अपि यत्र नीयते, तदा तस्य मानम् अधिकम् अस्ति। अतः गतचापस्य ज्या एव विशोध्यते। न यस्य मानम् अधिकम् अस्ति तद् मानं कथं विशोधयितुं शक्यते? अतः यदा चापस्य अभीष्टज्यामानं यथा अस्माभिः स्वीकृतं, तस्मात् ततः यद् मानं किञ्चित् न्यूनम् अस्ति तद् मानं, तत् ज्यामानं विशोधनीयम्। अत्र 18तमी चापस्य ज्यामानं विशोधितं। तदा शेषत्वेन 52 कला, 40 विकला अत्र प्राप्ताः। तदा एतावत् अत्र चापः तु आगतः, 18तमी चापः तु आगतः, 18 चापाः गताः। यदि 18 चापानां 25+200 इत्यनेन संगुण्यते चेत्, तदा तत्र मानम् अस्माभिः यद् मानं प्राप्तं तद् मानं भवति 18 चापानां कलात्मकमानं। परन्तु अत्र किमस्ति? अत्र एतस्य चापः कः, तस्य साधनम् अत्र क्रियते। तदा अत्र पुनः एकवारं ज्यां प्रोञ्झशेषं ज्यां प्रोञ्झशेषं, प्रोञ्झ नाम विशोधनं क्रियते। अत्र पश्यन्तु, ज्यां कृतं विशोधितं, ज्यां विशोधितम् अभीष्टज्यामानात् ज्यां विशोधितं। तदा तत् यद् शेषं प्राप्तं तस्मिन् शेषे तत्त्वाश्वीहतं, तत्त्व नाम 25 तत्त्वानि, अश्वी नाम अश्विनी कुमार, द्वौ स्तः, तस्य नाम अपि अस्ति अश्विनी कुमाराणां। तर्हि रिपुदमन जी, भवान् वक्तुं शक्यते, अश्विनौ द्वौ स्तः, देवानां
देवानां वैद्यौ स्तः तर्हि तेषां नाम जानाति वा? हाँ महोदय, अश्विनी कुमार। नासत्य दशर, लिखतु टिप्पणी पुस्तिकायां दशर। दशर अपि अश्विनी कुमारः द्वितीयः अस्ति। एकः अस्ति नासत्य, नासत्य दशरः। एतौ द्वौ अश्विनौ भवतः देवानां वैद्यौ स्तः। अतः तेषां नामानि अपि अत्र ज्ञातानि। तत्त्वाश्वीहतम्, एतस्य मानस्य शेषं यद् प्राप्तं तस्मिन् माने तत्त्वाश्वीहतं क्रियते। अत्र कुर्मः। तदा किं तद् तद् विवरोद्धितं विवर नाम अंतरम। तत् विवरोद्धितं विवर यद अस्ति, विवर नाम अंतरम। अंतरम कयोः अंतरम? अष्टादशतमी चापस्य ज्यामानं नवदशतमी चापस्य ज्यामानं यदस्ति तयोः तयोः विवरम, तयोः विवरम नाम अत्र अत्र लिखामि। विवरम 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 नाम गतगम्यांतरम, गत गतगम्य ज्यांतरम। तर्हि गम्य ज्या भवति 3256, गत ज्या भवति 3176। तदा यदमानमस्ति तदमानमस्ति 79। अत्र पश्यन्तु, 3256 एतद्मानमस्ति नवमी तमी चापस्य। एतद्मानमस्ति अष्टादशतमी चापस्य। एतद् अस्ति अष्टादशतमी चापस्य जामानात् अष्टादशतमी चापस्य जामानं विशोधनीयं। तदा एतावत् कलात्मकमानम् अत्र प्राप्तं। तद्मानमस्ति विवरम, विवरम अस्ति विवरम, विवरम नाम अंतरम, गतगम्य ज्यांतरम नाम विवरम। अत्र विवर शब्दः प्रयुक्तः। उद्धृतं विवरेण विभागः दीयते 79 अत्र लिखितम्। अत्र पश्यन्तु पुनः एकवारं। यदि अभीष्ट ज्यामानं यदस्ति तस्मात् मानात् गत चापस्य ज्यामानं विशोध्यते। यद् शेषत्वेन लभ्यते तद् शेषं भवति ज्यारूपात्मकम्। एतस्मिन् ज्यारूपात्मके कति कलात्मक चापः अस्ति तदपि ज्ञातव्यम्। अतः तस्य ज्ञानाय किं क्रियते? तस्य ज्ञानाय सर्वादौ एतस्य शेषस्य उपस्थापनं क्रियते। तदा तस्मिन् शेषे तत्त्वाश्वी हतं, हतं नाम गुणा, हतं नाम गुणा, गुणा क्रियते। उद्धृतं नाम विभागः। अत्र हतं नाम गुणा, उद्धृतं नाम विभागः। अत्र तत्त्वाश्वीहतम्, अत्र तत्त्व अश्वीहतं, हतं नाम गुणा, गुणा क्रियते। कस्मिन् माने? शेषं, शेष यदस्ति प्रोञ्छ शेषं यदस्ति। वस्तुतः भागफलेन शेषः अपि लभ्यते, परन्तु अत्र शेषः यद् लब्धं तद् अन्तरेण एव। अतः शेषं
तत्त्वाश्वीहतम् एतावत् पर्यन्तमस्ति। तदा तद्विवरोद्धितं विवर अस्ति, एतद् विवर अस्ति, अन्तरं गतगम्यान्तं नाम विवरम् अत्र मया उपस्थापितमेव। तदा अनेन विवरेण विभज्यते। तदा अधुना गुणा कुर्मः। 40 इत्यस्य गुणा अस्ति 5 4 ज़ 20, 2 4 2 ज़ 8 और 2 10 1 5 2 ज़ 8 9। अत्र पश्यन्तु 4 पंजे 20, 0 2, 4 दूनी 8, 2 10, 1 4 दूनी 8 9। अत्र 52 इत्यस्य गुणा 52 5 ज़ 260, 280, 28 कैरी हुआ। तदा 52 2 ज़ 104, 104 प्लस 28 132, 13 152 multiplied 2 104 plus 13 117। पुनः एक बार 52 5 ज़ा 280, 280 इत्यस्य शून्यम् अत्र 28 भाग लब्धिरूपेण। अत्र 52 2 ज़ा 104 प्लस 28 132 तस्य द्वि अत्र 13 अत्र पुनः लब्धिरूपेण 52 इत्यस्य द्विगुणं 104 प्लस 13 170 डिवाइडेड बाय 79। अत्र पुनः एतद्मानं विकलात्मकमानम्, एतद्मानमस्ति विकलात्मकमानम्, एतद्मानमस्ति कलात्मकमानम्। अत्र षष्ठी संख्यातः अधिकः एतद्मानम्, अतः षष्ठी भी विभज्यते। अत्र एतस्मिन् माने षष्ठी भी विभज्यते। षष्ठी अत्र एकस्मिन् अन्यस्मिन् स्थाने कृत्वा एव स्थापनं कुर्मः। दृश्यते न वा? षष्ठी वंजा षष्ठी अत्र लब्धिरु इतः शून्यं नीयते। षष्ठी 5 ज़ा अत्र शून्य अधिकः अतः शून्यं स्थाप्यते। अत्र 150 अत्र योजनीयम्। 150 कला अत्र पश्यन्तु किमर्थम् एषा प्रक्रिया किमर्थं क्रियते। एतद् मानमस्ति विकलात्मकमानं, विकलात्मकमानं षष्ठीतः अधिकम् अस्ति चेत् तदा तस्य परिमार्जनं क्रियते। यथा कलात्मकमानमस्ति तस्य कलात्मकमाने एव गमनं भवेत्। अतः इति धिया तस्य उपस्थापनं लब्धिरूपेण यद् प्राप्तं, यतोहि षष्ठी विभज्यते सति 50 आगतम् इत्यस्य योगः अग्रे क्रियते। अग्रे नाम कलात्मके। अत्रापि कलात्मकमानम् अत्रापि कलात्मकमानम्, अनयोः योगः अस्ति। तदा अत्रैव उपस्थापयामि अनयोः योगः। 11720 इत्यस्मिन् 150 योज्यते। तदा 07811। अत्र पश्यन्तु पंचविंशत्याधिकद्विशतम् इत्यस्य गुणा 250 संख्याभिः क्रियते। तदा भवति 11,000 720 कलात्मकम्। यदि 40 भी गुण्यते चेत् तदा 9,000 संख्या। 9,000 विकलामानम् अस्ति। विकला कदापि
षष्टितः अधिकं नास्ति, अतः षष्टिः विभज्यते। भागफलं यत् प्राप्तं तद् कलात्मकं, कलात्मकमानम् अत्र युज्यते, तदा यत्र कलात्मकमानं प्राप्तं, कलात्मकमानं यथा अस्माभिः प्राप्तं तद् भवति 11,000, 800, 70 कलात्मकम्। एतस्मिन् नव नवसप्तति इत्यस्य भागः दीयते, तदा कदाचित् 50,000 आयाति। अत्र कुर्मः एकवारं कैलकुलेटर मध्ये पश्यन्तु एकवारम्। डबल 1,870 डिवाइडेड 79। अत्र पश्यन्तु 50,000+100 एतद् मानम् आगतं। 50,000+100 एतद् मानमस्ति कलात्मकमानम्। एतस्य मानस्य योगः कुत्र क्रियते? पुनः अत्र ध्यानेन पश्यन्तु एकवारम्। 11,870 कलात्मक माने 79 संख्याभिः विभज्यते, तदा 50,000+100 आगतम्। अत्र 18तमी चापः व्यतीताः। गतः, तदा एक चापस्य मानं किमस्ति? 225 मल्टिप्लाई 18। तदा किं मानमस्ति? 4,050 कलात्मक। अत्र पश्यन्तु 18 5 जा 90, 0 9, 18 2 जा 36, 36 and 9 45, अत्र 5 then 4 carry, 18 2 जा 36 और 4 40। एतावत् कलात्मक मानमस्ति चापस्य। चापः 18तमी चापस्य एतावत् मानम्, परन्तु अत्र 250 कला 40 विकला ज्यायाः चापात्मकं मानं किं प्राप्तम्? 50,000+100 कलात्मकम्। तदा एतस्य योगः अपि अत्रैव कर्तव्यम्। 150 इत्यस्य योगः अत्रैव कर्तव्यम्। 4200 कलात्मकम्। ध्यानेन चिन्तयन्तु। यथा उदाहरणम् अभीष्ट चापस्य स्वीकृतः, चापस्य ज्यामानम् अस्माभिः प्राप्तं, तस्यैव अभीष्ट ज्यायाः अभीष्ट चापमानम् अत्र आनीतम्। अत्र ध्यानेन पश्यन्तु मित्राणि। यथा उदाहरणं तत्र स्वीकृतम्, अभीष्ट चापस्य आधारेण अभीष्ट ज्यायाः मानं कथं साध्यते, ततः तस्य उदाहरणस्य एव अत्र प्रतीपं क्रियते। प्रतीपं नाम यथा अभीष्ट चापः स्वीकृतः, अभीष्ट चापस्य ज्यामानं यथा आगतः, तद्वतेव अत्र अभीष्ट ज्या अत्र तदेव स्वीकृतं यथा आगतं, तस्य आधारेण विपरीतक्रमेण अत्र
विपरीतक्रमेण नाम यथा चापस्य ज्यामान साधनाय क्रमः उपदिष्टः तस्य क्रमस्य व्यत्ययः विपरीतम् अत्र क्रियते। तदाशिक अनुपातः अपि विपरीतं क्रियते। तेन किमस्ति, तेन ज्यामाने चापस्य मानमत्र आगतम्। अत्र पुनः पश्यन्तु, अभीष्टचापः ज्ञातव्य, अभीष्टचापः ज्ञातव्य, अभीष्टजा अस्ति, अभीष्टजा अस्ति 3229 कला 40 विकला। एतस्मिन् माने मानस्य समीपे कस्य जामानम् अस्ति तद् 24 जामाने पश्यन्तु। तदा एतस्य समीपे अस्ति 18तमी चापस्य जामानम्, तद् मानमस्ति 3177। तदा अभीष्टजामानात् गत 18तमी चापस्य जामानं विशोध्यते, तद् मानमस्ति 250 कला 40 विकला शेषत्वेन लब्धम्। एतस्मिन् अंतरे शेषम्, एतस्मिन् शेषे तदा तत्त्वाश्वीहतं क्रियते, अर्थात् 25+200 इत्यनेन गुण्यते। तदा इतोपि विवरम् उद्धृतं, तद् विवरं नाम 18तमी चापस्य जामानम् 19 चापस्य जामानम् अनयोः अन्तरं भवति। अनयोः अन्तरं यद् अस्ति तद् अस्ति 89 इत्यस्य विशोधनम् अत्र क्रियते। तदा यद् गुणत्वेन प्राप्तं, यतोहि 250 कला 40 विकला इत्यस्मिन् 25+200 इत्यस्य गुणनं क्रियते। तदा सर्वादौ 250 इत्यस्य गुणनं 11,720 संख्या आगतम्। तदा यदि 40 इत्यस्य गुणा 225 इत्यनेन क्रियते, तदा 9,000 आगतम्। 9,000 भवति विकला, 11,720 भवति कला। यदि 9,000 अस्ति विकला स्थाने तु कदापि षष्ठिताधिकं नास्ति, अतः विकलायाः कलात्मकं करणं क्रियते। षष्ठिभिः विभज्यते, षष्ठिभिः विभज्येन यद्मानमस्ति अत्र 50+100 कला मानम् आगतम्। तदा एतस्य योगः यथा अत्र 11,000 कला 11,720 कलात्मकं मानमस्ति, तस्मिन् माने एतस्य योगः क्रियते। यदि योगः क्रियते चेत् तदा 11,870 कलात्मकं मानमस्ति। एतस्मिन् माने 79 इत्यस्य विभागः दीयते। तदा 50 कला 100 अर्थात 150 कलात्मक चाप आगतम। ये चाप आ गई, देखिए जब चाप आ गई तो पहले 18वीं चाप थी, उस 18वीं चाप का मान क्या हुआ, एक चापस्य मानम अस्ति 25+200 कलात्मकम्। एतस्मिन् माने अष्टादश संख्या भी गुण्यते। तदा यदमानम् अस्ति 4050, एतावत् मानमस्ति चापस्य मानम्। एतस्मिन् चापस्य माने शेषे यद् चापस्य मानमस्ति तद् प्राप्तं, तस्य योगः क्रियते। तदा अस्माभिः यद् प्राप्तं तद् भवति अभीष्टचापस्य मानम्, अभीष्टचापः अत्र आगतः। यत्र अस्माभिः अभीष्टचापः लिखितः तत्रैव एतस्य ज्ञानं कृतं, तद् स्थापनीयम्। अभीष्टचापः अस्ति एतावत् अभीष्टचापस्य ज्या अस्ति एतावत्, एतस्य अभीष्टज्यायाः चापः अस्ति एतावत्।
ये माइकल जैक्सन का डांस है भाई, उल्टा चलेगा। एक स्टेप आगे रखना है, उसी को वापस रखना है। यही शास्त्र की खूबसूरती है इसकी। जी। अक्षर है चेकिंग, किम, चेक, क्रॉस वेरीफाई, क्रॉस वेरिफिकेशन। क्रॉस वेरिफिकेशन अपि अस्ति। आम्। इतोपि अत्र कुत्रचित् अस्माकं पार्श्वे जा अस्ति, हम्म, चापस्य आनयनं कर्तव्यं। कुत्रचित् चापः अस्ति, जामानं कर्तव्यं। नमः। चाप अस्ति, जामानं कथम? अरे धनुष बनाना है तो डोरी कितनी चाहिए और लकड़ी कितनी चाहिए पता होना है। यदि लकड़ी पता है तो डोरी भी पता चल जाएगी, यदि डोरी पता है तो लकड़ी पता चल जाएगी। अन्योन्य आश्रित संबंध अस्ति। एकस्य साधनेन अपरस्य साधनम्। यदि चापा अस्ति, ज्यामानं कथं भवेत् तस्य उपस्थापनमपि हरिश्चन्द्रेण कृतम्। यदि ज्या अस्ति तस्य चापः कथं ज्ञायते तद् तस्य विषयकं ज्ञानम् अद्य अपि उपस्थाप्यते। एतावत्पर्यन्तमेव अत्र समाप्यते। हरि ओम्। सहनाववतु सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति ही शांति ही शांति ही। सर्वेभ्यो नमो नमः। श्वः मिलामः।